अथ सप्तषष्टितमः सर्गः। एवमुक्तस्तु हनुमान् राघवेण महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। इदमुक्तवती देवी जानकी पुरुषर्षभा पूर्ववृत्तमभिज्ञानं चित्रकूटे यथा तथं सुखसुप्ता त्वया सार्धं जानकी पूर्वमुत्थिता वायसः सहसोत्पत्य विददारस्तनान्तरम् पर्यायेण च सुप्तस्त्वं देव्यङ्के भरताग्रज। पुनश्च किल पक्षी स देव्या जनयति व्यथा ततः पुनरुपागम्य विददारभृशं किल ततस्त्वं बोधितस्तस्या शोणितेन समुक्षितः वायसेन च तेनैवं सततं बाध्यमानया। बोधितः किल देव्या त्वं सुखसुप्तः परं तप तां च दृष्ट्वा महाबाहो दारितां च स्तनान्तरे आशीविष इव क्रुद्धस्ततो वाक्यं त्वमूचिवान् नखाग्रैः केन तेभिरुदारितं वै स्तनान्तरम् कः क्रीडति स रोषेण पञ्चवक्त्रेण भोगिना निरीक्षमाणः सहसा वायसं समुदैक्षथाः नखैः सरुधिरैस्तीक्ष्णैस्तामेवाभिमुखं स्थितम् सुतः किल स शक्रस्य वायसः पततांबरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहो कोपसंवर्तिते क्षणः वायसे त्वं यथा क्रूरां मतिं मतिमताम्बर सदर्भसंस्तराद् गृह्य ब्रह्मास्त्रेण न्ययोजयः स दीप्त इव कालाग्निर्जज्वालाभिमुखं खगम् सत्वं प्रदीप्तं चिक्षेप दर्भं तं वायसं प्रति ततस्तु वायसं दीप्तः सदर्भो नु जगामः भीतैश्च सम्परित्यक्तः सुरैः सर्वैश्च वायसः त्रीन् लोकान् सम्परिक्रम्य त्रातारं नाधिगच्छति पुनरप्यागतस्तत्र त्वत्सकाशमरिन्दम त्वं तं निपतितं भूमौ शरण्यः शरणागतम् वधार्हमपि काकुत्स्थकृपया परिपालयः मोघमस्त्रं न शक्यं तु कर्तुमित्येव राघव भवांस्तस्याक्षिकाकस्य हिणस्ति स्म सदक्षिणम् राम त्वां स नमस्कृत्य राज्ञो दशरथस्य च विसृष्टस्तु तदा काकः प्रतिपेदे स्वमालयम् एवमस्त्रविदां श्रेष्ठः सत्त्ववाञ्छीलवानपि किमर्थमस्त्रं रक्षस्सु न योजयसि राघव न दानवा न गन्धर्वा नासुरा न मरुद्गणाः तव रामरणे शक्तास्तथा प्रतिसमासितुम् तव वीर्यवतः कश्चिन्मयि यद्यस्ति सम्भ्रमः क्षिप्रं सुनिशितैर्बाणैर्हन्यतां युधि रावणः भ्रातुरादेशमाज्ञाय लक्ष्मणो वा परं तपः स किमर्थं नरवरो न मां रक्षति राघवः शक्तौ तौ पुरुषव्याघ्रौ वायुवग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन्महदस्ति न संशयः समर्थौ सहितौ यन्मां न रक्षेते परं तपौ वैदेह्यावचनं श्रुत्वा करुणं साधुभाषितम् पुनरप्यहमार्यान्तामिदं वचनमब्रुवम् त्वच्छोकविमुखो रामो देवि सत्येन ते शपे रामे दुःखाभिभूते च लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम् अस्मिन्मुहूर्ते दुःखानामन्तं द्रक्ष्यसि भामिनी तावुभौ नरशार्दूलौ राजपुत्रौ परं तपौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे रौद्रं रावणं सह बान्धवम् राघवस्त्वां वरारोहे स्वपुरीं नयिताध्रुवम् यत्तु रामो विजानीयादभिज्ञानमनिन्दिते प्रीतिसञ्जननं तस्य प्रदातुं तत्त्वमर्हसि साभिवीक्ष्य दिशः सर्वा वेण्युद्ग्रथनमुत्तमम् मुक्त्वा वस्त्राद्ददौ मह्यं मणिमेतं महाबला प्रतिगृह्य मणिं दोर्भ्यां तव हेतो रघुप्रिया
शिरसा सम्प्रणम्येना महमागमने त्वरे गमने च कृतोत्साहमवेक्ष्य वरवर्णिनी विवर्धमानं च हिमामुवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पगद्गदभाषिणी ममोत्पतन सम्भ्रान्ता शोकवेगसमाहता मामुवाच ततः सीता सभाग्योऽसि महाकपे यद्रक्ष्यसि महाबाहुं रामं कमललोचनं लक्ष्मणं च महाबाहुं देवरं मे यशस्विनं सीतयाप्येव मुक्तोऽहमब्रुवं मैथिलीं तथा पृष्ठमारोह मे देवि क्षिप्रं जनकनन्दिनी यावत्ते दर्शयाम यद्य ससुग्रीवं सलक्ष्मणं राघवं च महाभागे भर्ता रमसिते क्षणे साब्रवीन्मां ततो देवी नैष धर्मो महाकपे यत्ते पृष्ठं सिषेवेऽहं स्ववशा हरिपुङ्गव पुरा च यदहं वीरस्पृष्टा गात्रेषु रक्षसा तत्राहं किं करिष्यामि काले नोपनिपीडिता गच्छ त्वं कपिशार्दूल यत्र तौ नृपतेः सुतौ इत्येवं सा समाभाष्य भूयः सन्देष्टुमास्थिता हनूमन् सिंह सङ्काशौ तावुभौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूया अनामयम् यथा च स महाबाहुर्मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात्तत्त्वमाख्यातुमर्हसि इदं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च ते ध्वास्तु हरिप्रवीर एतत्तवार्या नृपसंयता सा सीता वचः प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितं यथा त्वं श्रद्धत्स्व सीतां कुशलां समग्राम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे सप्तषष्टितमः सर्गः।